नमो तस् भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस् भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस् भगवतो अरहतो सम्मा सम्बुद्धस्स इति पिसो भगवा अरहं सम्मा सम्बुद्धो विद्याचरण सम्पन्नो सुगतो विदुवानुत्तरो पुरुष धम्म सारथि सत्था देव मनुष्याणां बुद्धो भगवाति स्वाख्यातो भगवता धम्मो संदेठिको अकालिको एपस्सिको औपनयिको पश्चात्तं वेदितव्यो इत्येषु पटिपन्नो भगवतो सावक संघो उजुपटिपन्नो भगवतो सावक संघो न्यायपटिपन्नो भगवतो सावक संघो सामीचिपटिपन्नो भगवतो सावक संघो यदिदं चत्वारि पुरेश योगानि अष्ट पुरेश पुग्गलायेष भगवतो सावक संघो आहुनेयो पाहुनेयो दक्षिणेयो अंजलि करणीयो अनुत्तरं पुण्यक्षेत्रं लोकस्याति एतेन सत्यवाज्येन पातु तं रत्नत्रयम् एतेन सत्यवाज्येन पातु तं रत्नत्रयम् एतेन सत्यवाज्येन पातु तं रत्नत्रयम् बाहुं सहस्रमभिनिर्मितसायुधं तं गिरिमेखलां उदितघोरससेन मारं दानादिधम्म विधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि मारातिरेकमभियुञ्जित शब्दरात्रिं घोरं पनारकमकमदद्यखं खं ते सुदं विधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि नालागिरिं गजवरं अतिमद्भूतं धावग्गिचक्रमसनीव सुदारुणं तं मेत्तं बुसेकविधिना जित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि उक्खेत खड्गमतिहत सुदारुणं तं धावन्ति योजनपतङ्गुलिमालवं तं युद्धेभिरङ्खतमनोजित्वा मुनिन्दो तं तेजसा भवतु ते जयमङ्गलानि कट्वानकट्टमुदरं इव गभ्यिनीयाचिन्ताय दोट्टवचनं जनकाय मध्ये संतेन सोमविधिना जित्वा मुनिन्दो
तं तेजसा भवतु ते जयमङ्गलानि सच्चं विहाय मतिसच्चकवादकेतुं वादाभिरोपितमनं अत्यन्तभूतं पञ्जापदीपजलितो जित्वा मुनिं दूतं तेजसा भवतु ते जयमङ्गलानि नन्दोपनन्दभुजगं विबुधं महिद्धिं उत्तेन तेन भुजगेन नमापयन्तो युद्धोपदेशविधिना जित्वा मुनिं दूतं तेजसा भवतु ते जयमङ्गलानि योगादित्यभुजगेन सुदक्षं ब्रह्मं विशुद्धज्योतिमिद्धिपकाभिधानं ज्ञानागदेन विधिना जित्वा मुनिं दूतं तेजसा भवतु ते जयमङ्गलानि तापि बुद्ध जयमङ्गल अष्टगाथायो वाचको दिन दिने सरते मतं दीत्वानेकविधानि चोपद्यवानि मुखं सुखं अधिगमेय नरो सपञ्जो एवं मे सुतं एकं समयं भगवसवत्ययं विहरति चेद्वने अनाथपिण्डिकस्य आरामे अथ को अन्यतरा देवता भिक्खं दायरात्या भिक्खं त्वन्ना केवलकप्पं जेतवनं उपादित्वा येन भगवतेनुपसङ्कमित्वा भगवन्तं अभिवादित्वा एकमन्तं अट्ठासी एकमन्तं धिताकोसा देवता भगवन्तं गाताय अज्यभासे बहुदेवा मनुष्या च मङ्गलानि अचिन्तयं आकाङ्क्षमानानुत्थानं ब्रूहि मङ्गलमुत्तमं असेवना च बालानां पण्डितानां च सेवना पूजा च पूजनीयानां एतं मङ्गलमुत्तमं पतिरूपदेशवासो च भुव्ये च कथपुण्यता आत्मसंमापनिधि च एतं मङ्गलमुत्तमं बाहुराज्यं च शिप्वां च विनयो च सुशिक्षितो सुभाषिता च या वाचा एतं मङ्गलमुत्तमं माता पितुपट्टानं बुद्धदारस्य सङ्गो अनाकुला च कम्मन्ता एतं मङ्गलमुत्तमं दानं च धम्मचर्या च ज्ञातकानं च सङ्गो अनवज्यानि कर्माणि एतं मङ्गलमुत्तमं आरति विरति पापमज्जपाना च संयमो अपमादो च धम्मेषु एतं मङ्गलमुत्तमं गारवो च निवासो च संदुष्टे च कथं युता कालेन धम्मश्रवणं एतं मङ्गलमुत्तमं
खं तेजसो अजस्ता समनानं च दर्शनं कालेन धम्म साकच्छायेतं उत्तमं तपोज ब्रह्मचर्या च आर्यसत्यान दर्शनं निब्बाण साच्यगिर्या च एतं मङ्गलमुत्तमं पुष्टस्य लोकधम्मे चित्तं यासनकम्पति अशोकं विरजं खेमं एतं मङ्गलमुत्तमं एतादृशानि कत्वान् सब्बद्धमपराजिता सब्बद्धसोत्थिं गच्छन्ति तं तेषां मङ्गलमुत्तमं दीयेतेन सत्यवाक्येन होतु ते जय मङ्गलम् एतेन सत्यवाक्येन होतु ते जय मङ्गलम् एतेन सत्यवाक्येन होतु ते जय मङ्गलम् यानि भूतानि समागतानि भूमानि वा यानि अन्तरिक्षेऽप्येव भूता सुमना भवन्तु अतो विदक्कच्च सुनन्तु बाधितं तस्मै भूतानि सामेतदभ्ये मित्रं करोथ मानुषिया पजाय दिवाच रतो च हरं ते बलिं तस्मै निरक्षत अपमत्तायां किञ्चिमित्रं हितबाहुरं वा सज्ञेषु आयं रत्नं पणितं ननु समं अद्धि तथागतेन इदं विबुद्धेरत्नं पणितं एतेन सत्येन सुअद्धियोतो कयं विरागं अमृतं पणितं यदज्जगारक्यमुनिसमाहितो न तेन धम्मेन समाधिं चेदं विधम्मे रत्नं पणितं एतेन सत्येन सुअद्धियोतो यं बुद्धदिष्ठो परिमन्नयेतो चिं समाधिमानन्तरिकं यमाहु समाधिना तेन समो न विद्यते इदं विधम्मे रत्नं पणितं एतेन सत्येन सुअद्धियोतो ये पुग्गला अष्टशतं पदत्था चत्वारि एतानि युगानि हन्ति ते दक्षिणेया सुगतस्य तावका एते सुदिम्नानि महाफलानि इदं विसङ्घे रत्नं पणितं एतेन सत्येन सुअद्धियोतो ये सुपयुक्ता मनसा दल्लेन निकामिनो गौतमसाधनं ते पत्तिपत्तामृतं विगह्य लब्धामुदानि बुद्धिं भुञ्जमाना इदं विसङ्घे रत्नं पणितं एतेन सत्येन सुअद्धियोतो यथेन्द्रखिलो पटविंसितो धिया चतुर्भिवादेभियसम्पकम्पियो ततोपमं सत्पुरुषं वदामि यो आर्यसत्यानि अवेच्य पश्यति इदं विसङ्घे रत्नं पणितं एतेन सत्येन सुअद्धियोतो ये आर्यसत्यानि विभावयन्ते गम्भीरपण्येन सुदेशितानि किञ्चापि ते हन्ति भूतापमत्तानते भवं अष्टमं आदियन्ति इदं विसङ्घे रत्नं
रत्नं पणितं एतेन सच्चेन सुवत्थियोतो सहवस्सदस्सन सम्पदाय तया सुधम्मा जहिता भवन्ति सक्काय दिट्ठिविचिकित्सितं च शीलब्धं वापि यदत्ति किञ्चित् चतुरपाये विपमुद्दो चाभिटानानि अभवोगातुम् इदं विहङ्गे रत्नं पणितं एतेन सच्चेन सुवत्थियोतो किञ्चापि शोकं मं करोति पापकं कायेन वाचा उदचेतसा वा अभवोऽसोदस्य परिच्छादाय अभवतादिट्ठपदस्य बुद्धायं विहङ्गे रत्नं पणितं एतेन सच्चेन सुवत्थियोतो पगुम्बे अथा पुष्टितज्ञे गिम्मानमासे पठमग्निं ततोपमं धम्मवरं अदेशये निब्बाणगामिं परमं हिताय इदं विबुद्धे रत्नं पणितं एतेन सच्चेन सुवत्थियोतो वरो वरण्यो वरदो वराहरो अनुत्तरो धम्मवरं अदेशये इदं विबुद्धे रत्नं पणितं एतेन सच्चेन सुवत्थियोतो केनं पुराणं नवं नत्थितं भवं विरद्धचित्राय चिके भवस्मिन् देखीन बीजाभिरुणिचङ्गानिभं दिदेरायथायं परिपोइदं विहङ्गे रत्नं पणितं एतेन सच्चेन सुवत्थियोतो यानि भूतानि समागतानि भूमानि वा यानि अन्तरिक्षे तथागतं देवमनुष्यपूजितं बुद्धं नमस्सामि सुवत्थियोतो यानि भूतानि समागतानि भूमानि वा यानि अन्तरिक्षे तथागतं देवमनुष्यपूजितं धम्मं नमस्सामि सुवत्थियोतो यानि भूतानि समागतानि भूमानि वा यानि अन्तरिक्षे तथागतं देवमनुष्यपूजितं संඝं नमस्सामि सुवत्थियोतो एतेन सच्चवाज्येन दुःखोपशमिन्तु ते एतेन सच्चवाज्येन भयोपशमिन्तु ते एतेन सच्चवाज्येन रोगोपशमिन्तु ते करणीयमत्तकुशलेन यं तं सन्तं पदम् अभिसमिच्य सक्कोजोच सोजोच सुवचोचस्य मुदो अनतिमाने सन्तोषकोच शुभरोच अप्गिच्चोच सर्वोत्तेहं इन्द्रियोच निपकोच अपगभ्भो कुलेषु अननुगिद्धो न च क्रोद्धं समाचरे किञ्चिदेन किञ्जो परे उपवदेयुं सुखिनो वा खेमिनो हन्तु सब्बे दत्ता भवन्तु सुखिदत्ता एके जीवानुभूतत्ते दशावतावरावानवशेषादिगाये महं तव
मज्जिमारस्य कानुकतुरादिट्टावायेव अद्यट्टाये चतुरे वसन्ति अविदूरे भूता वा सम्भवे जीवा सब्बे दत्ता भवन्तु सुखितत्तालपरोपणं निकुब्बेत नातिमन्येत कथजिनं कंते व्यारोसना पटिगलं ज्ञानान्यमन्यस्य दुःखमिच्छेय माता यथानियं बुद्धं आयुषायेकपुत्रमनुरक्के एवं सर्वभूतेषु मानसं भावये अपरिमाणं मेत्तं च सर्वलोकस्मिन् मानसं भावये अपरिमाणं उद्धं अधो च तिर्यं च असंवादं अवेरं असपत्रं दिष्टं चरं निसिंहो आशयानो वा यावतस्य विगतमिद्धो एतं सतिं अधिष्ठेय ब्रह्ममेतं विहारं इदमावोदिष्ठें च अनुपगमशीलवादास्यनेन सम्पन्नो कामेषु विनय्यगेधं नैलातो गभ्भरेयं पुनरेतेन सत्यवाज्येन सोत्थिते होतु सर्वदा एतेन सत्यवाज्येन सोत्थिते होतु सर्वदा एतेन सत्यवाज्येन सोत्थिते होतु सर्वदा एवं मे सुतं एकं समयं भगवन् सात्त्यं विहरति जेतवने अनाथपिण्डिकस्य आरामे तत्र घो भगवा भिक्खो भिक्खवो ते भदं तेति ते भिक्खो भगवतो पच्चसोऽसुं भगवाये तदवोच्य भूतभुवं भिक्खवे देवासुरसङ्गमो समुपबुलो अहोचे अथ को भिक्खवे राको देवानमिन्दो देवे तावतीं सत्मन्ते धीराचे मारिषा देवानां सङ्गमगतानां उपज्येय भयं वा चम्बितत्तं वा रोमहंसो ममेव तस्मिन् समये धयग्रं उल्लोकयात् ममं निवो धयग्रं उल्लोकयतं यं भविष्यति भयं वा चम्बितत्तं वा रोमहंसो वा सोपयिष्यति नो चे मे धयग्रं उल्लोकयात् अथ प्रजापतिस्य देवराजस्य धयग्रं उल्लोकयात् प्रजापतिस्य वो देवराजस्य धयग्रं उल्लोकयतं यं भविष्यति भयं वा चम्बितत्तं वा रोमहंसो वा सोपयिष्यति नो चे प्रजापतिस्य देवराजस्य धयग्रं उल्लोकयात् अथ वरुणस्य देवराजस्य धयग्रं उल्लोकयात् वरुणस्यैवो देवराजस्य धयग्रं उल्लोकयतं यं भविष्यति भयं वा चम्बितत्तं वा लोमहंसो वा सोपयिष्यति नो चे वरुणस्य देवराजस्य धयग्रं उल्लोकयात् अथ ईशानस्य देवराजस्य धयग्रं उल्लोकयात् ईशानस्यैवो देवराजस्य धयग्रं उल्लोकयात्
yang bhavisati bhayang vachambitattam valomehang sovaso pahiyissati tang bhopana bhikkhave rakkasva devanamindasya dajaggam ullokayatang pajamadesva devarajasya dajaggam ullokayatang varunasva devarajasya dajaggam ullokayatang ishanasva devarajasya dajaggam ullokayatang yang bhavisati bhayang vachambitattam valomehang sovaso pahiyetapino vipahiyete tang kissahetu sakko bhikkave devanamiudo avitarago avitadoso avitamoho bheroccam bheotrasi palayiti aham ceko bhikkave evam vadami sacetum mahang bhikkave aranyagatanam va rukkhamulagatanam va sunyāgaragatanam va uppajjeya bhayang va chambitattam va lomahang sovamameva tasmin samare anussareyat itipiso bhagava arahang samma sambuddho vijjācarana sampanno sugato lokavido anuttaro purisa dhammasarati sattva deva manussanam buddho bhagavate mamang ivo bhikkave anussaratam yang bhavisati bhayam vachambitattam valomehang sovaso pahiyissati noce mang anussareyat atadhammam anussareyat swakato bhagavata dhammo sanditthiko akaliko epassiko opanayiko paccattam veditabbo viñño ete dhammam ivo bhikkave anussaratam yang bhavisati bhayang vachambitattam valomehang sovaso pahiyissati noce dhammam anussareyat sangham anussareyat supatipanno bhagavato sāvaka sangho ujupatipanno bhagavato sāvaka sangho nyāyapatipanno bhagavato sāvaka sangho sāmeci patipanno bhagavato sāvaka sangho yadidam jattare purisa yogani aṭṭha purisa puggala esa bhagavato sāvaka sangho āuneyo pāuneyo dakkhineyo anjali karaniyo anuttaram puññakhettam lokassa devaṅgam ivo bhikkave anussaratam yang bhavisati bhayam vachambitattam valomehang sovaso pahiyissati tang kissahetu tathāgato bhikkave arahang samma sambuddho vitarago vitadoso vitamoho abhinuvacchambi anutrādi apalayete tamavoca bhagavāidam vattā sugato attā parang etadavoca aranye rukkhamule vāsunyākāreva bhikkavo anussareta sambuddhaṃ bhayam tummākanoti yānoce buddhaṃ sareyāt lokajettam
नराधभं अथ धम्मं सरेयाथ नियानिकं सुदेतितं नो चेदम्मं सरेयाथ नियानिकं सुदेतितं अथ संघं सरेयाथ पुण्याख्येत्तं अनुत्तरं एवं बुद्धं सरं दानं धम्मं संघं च भिक्खवो भयं वा छम्बि तत्तं वा लोभं सो न हेस्सति जयासनगता वीराजेत्वा मारं सवाहिनीं चतुषाच्चामतरसङ्गेऽपि विंशो नरासभातह्नाङ्करादयो बुद्धाट्ठवीसति नायका सभ्ये पतिष्ठिता तुह्यं मद्धकेते मुनीश्वरा शिरे पतिष्ठिता बुद्धा धम्मो च तव संघोपतिष्ठितो तुह्यं मुरे रब्बगुणाकरो हदये अनुरुद्धो च सारिपुत्रो च दक्षिणे कुण्डज्ञो पिठ्ठिभागस्मिन् मुग्गल्लानो शिवामके दक्षिणे सवने तुह्यं आहुं आनन्दराहुला कश्यपो च महानामो उभो संवामसोतके केशं ते पिठ्ठिभागस्मिन् सूर्यो वियपमङ्गलो निशिनो सिरिसम्पन्नो शोभितो मुनिपुङ्गवो कुमारकश्यपो नामे महेशि चित्रपादको सोतोऽयं वदने नित्यं प्रतिष्ठासि गुणाकरो पुण्यो अङ्गुलिमालो च उपालेनाङ्गजीवने थेरा पञ्चमे जाता ललाटे तिलका तव शेषासीति महाथेरा विजिता जिनसावका जलं दासीलतेजेन अङ्गमङ्गे तु संस्थिता रत्नं पुरतो दक्षिणे मित्रसुत्रकं धजगं पच्यतो वामे अङ्गुलिमालकं खन्दमोरपरितं च आटानाट्यसूत्रकं आकारच्छदनं आशीषेधापाकारसंहिता जिनानाबलसंयुक्ते धम्मपाकारलङ्कते वसतो ते चतुर्विच्चेन सदा बुद्धपञ्जरे वातपित्तादिसंजाता बाह्यजत्पद्वासे विलयं यन्तो अनन्तगुणतेजसा जिनपञ्जरमज्जट्ठं विहरं तं महीतले सदा पालयन्तु त्वं सभ्ये ते महापुरिषा सभायिच्चेवमच्चन्दगतो दुरर्थो जिनानुभावेन जितोपपद्मो बुद्धानुभावेन अतारिसङ्घो चरासि तद्धम्मनुभावपालितो इच्चेवमच्चन्दगतो दुरर्थो जिनानुभावेन जितोपपद्मो धम्मानुभावेन हतारिसङ्घो चरासि तद्धम्मनुभावपालितो इत्येवमच्चन्दगतो दुरर्थो जिनानुभावेन जितोपपद्मो संघानुभावेन हतारिसङ्घो चरासि तद्धम्मनुभावपालितो तद्धम्मपाकारपरीक्षितो से अड्ढा
कार्यान्नदिशासु हन्ति इत्थन्तरे अट्ठनाथा भवन्ते युद्धं वितानं वजिनाठिता ते भिन्दन्तो मारथेनं तपतिरचिठितो बोधिमारुह्य दत्ता मोग्गल्लानोऽधिवामे वसति भुजतटे दक्षिणे सारिपुत्रो धम्मो मध्ये उरग्निं विहरति भवतो मोग्गतो मोरयोनिं सम्पत्तो बोधिसत्तो चरणयुगगतो भानुलोकेकनाथो सब्भावमङ्गलमुपद्रवदुर्निमित्तं सभ्येति रोगगादोषमशेषनिन्दा सब्बान्तराय भयदोषुपिनं अकन्तं बुद्धानुभावपवरेण पयातु नाशं सब्भावमङ्गलमुपद्रवदुर्निमित्तं सभ्येतिरोगगादोषमशेषनिन्दा सब्बान्तराय भयदोषुपिनं अकन्तं सङ्घानुभावपवरेण पयातु नाशं तन्नाङ्करो महावीरो मेधाङ्करो महायतो शरणाङ्करो लोकहितो दीपाङ्करो युतीन्द्रो कोण्डाङ्यो जनपामुखो मङ्गलो पुरुषासमो सुमनो सुमनो धीरो रेवतो रतिवर्धनो शोभितो गुणसम्पन्नो अनोमदस्यि अनुत्तमो पदुमो लोकपाज्योतो नारदो वरसारथि पदमुत्तरो सत्सारो सुमेधो अग्रपुङ्गलो सुजातो सब्बलोकगोपियदास्ये नराधभो अर्थदास्ये कारुणिको धम्मदास्ये तमोनुदो सिद्धत्तो असमो लोके दिशो वरद संवरो पुत्सो वरद संबुद्धो विपासी च अनुपमो शिखे सब्बहितो दत्ता विश्वभो सुखदायको ककुसन्धो सत्यवाहो गुणागमनो रणञ्जो कत्पोजिरिसम्पन्नो गोतमो सक्यपुङ्गवो ते संसच्येन शीलेन कान्तिमित्रफलेन च दीपितम् अनुरक्षन्तु आरोग्येन सुखेन च ते संसच्येन शीलेन कान्तिमित्रफलेन च दीपितम् अनुरक्षन्तु आरोग्येन सुखेन च सच्चेन शीलेन कान्तिमित्रफलेन च ते पितम् अनुरक्षन्तु आरोग्येन सुखेन च सिरिधितिमतिते लोडय सिद्धिमयिद्धिमहागुण अपरिमित पुण्याधिकारस्य सब्बान्तराय निवारण समर्थस्य भगवतो अरहतो सम्मा सम्बुद्धस्य द्वात्रिंश महापुरुष लक्षणानुभावेन अशीत्यनुव्यञ्जन लक्षणानुभावेन अष्टोत्तर शतमङ्गल लक्षणानुभावेन छप्पन्न रंशानुभावेन केतुमालानुभावेन दश पारमितानुभावेन दश उपपारमितानुभावेन दश परमत्थ पारमितानुभावेन शील समाधिपञ्चानुभावेन बुद्धानुभावेन धम्मानुभावेन संघानुभावेन तेजानुभावेन विद्यानुभावेन
බලානුභාවේන ඤෙය්‍ය ධම්මානුභාවේන චතුරාසේත තහස්ස ධම්මක්ඛන්ධානුභාවේන නව ලෝකෝත්තර ධම්මානුභාවේන අට්ඨංගික මග්ගානුභාවේන අට්ඨ සමාපත්ත්‍යානුභාවේන චල භිංගානුභාවේන මෙත්තා කරුණා මුදිතා උපේක්ඛානුභාවේන සබ්බ පාරමිතානුභාවේන රතනත්‍රය සරණානුභාවේන තුයං සබ්බ රෝග ශෝක උපද්දව දුක්ඛ දෝමනස්සුපායාසා විනස්සන්තෝ සබ්බ සංකප්පා තුයං සමිජ්ජන්තෝ දීඝායුකෝ හෝතු සත්වස්ස ජීවේන සමංගිකෝ හෝතු සම්පදා ආකාද පබ්බද වන භූමි තටාක ගංගා මහා සමුද්ද ආරක්ඛ දේවතා සදා තුම්මේ අනුරක්ඛන්තු සබ්බ බුද්ධානුභාවේන සබ්බ ධම්මානුභාවේන සබ්බ සංඝානුභාවේන බුද්ධ රතනං ධම්ම රතනං සංඝ රතනං තින්නම් රතනානං ආනුභාවේන චතුරාසේ තෙතස්ස ධම්මක්ඛන්ධානුභාවේන පිටකත්ථයානුභාවේන ජින ශාවකානුභාවේන සබ්බේතේ රෝගා සබ්බේතේ භයා සබ්බේතේ අන්තරායා සබ්බේතේ උපද්දවා සබ්බේතේ දුන්නිමිත්තා සබ්බේතේ අවමංගලා විනස්සන්තෝ ආයු වඩ්ඩකෝ ධන වඩ්ඩකෝ සිරි වඩ්ඩකෝ යස වඩ්ඩකෝ බල වඩ්ඩකෝ වන්න වඩ්ඩකෝ දුක වඩ්ඩකෝ දුක්ඛප්පදා දුක්ඛ රෝග භය වේලා ශෝකාසංතතු පද්දවා අනේකාන්තරායා විනස්සන්තු ච තේජසා ජය සිද්ධි ධනං ලාභං සොත්ති භාග්‍යං සුඛං බලං සිරියායු ච වන්නෝ ච භෝගං උද්ධි ච සත්වා සත්වස්සා ච ආයු ච ජීව සිද්ධි භවන්තු තේ पूरेत्वा पारमी सब्बे सब्बे पच्चेक नायका शिवले गुण तेजेन परित्रं तं भनामहेन जालिलीति जालिता वियायि उवामयि स्वाहा बुद्ध स्वामी बुद्ध सत्यं नाशासि मे च मोदि संज्ञान जालिति संजलिं देव मनुष्य पूजितं सब्ब लाभा भवन्तु ते शिवली च महाथेरो सोरहो पच्चयादिनं प्रियो देव मनुष्यानं प्रियो ब्रह्माणमुत्तमो प्रियो नागसुपन्नानं प्रीनिन्द्रियं नमामहं पदुमुत्तरो नाम जिनो सब्ब धम्मेषु कुमायितो दत्तदासम्मिकप्पे उपज्जिनायको धाताहं द्वारमूलोऽहं महादुःखसमप्पितो माता मे चन्ददानेन एव मातसु दुःखिता केशेषु छिज्यमानेषु अर्हद्रमपापुनिं देवानागा मनुष्या च पाच्ययानुपनिन्ति मे पदुमुत्तर नामं च विपास्यं च विनायकं सम्पूजयं पमुदि
उदितो पच्येहि विशेषतो ततो तेषां विशेषेण कामानं विपुलोत्तमं लाभं लभामि लभ्यत् वने गामे जले तले तदा देवोपनीतेहि ममत्ताय महामति वाच्येहि महावीरो ससङ्गो लोकनायको उपट्ठितो मया बुद्धो गन्त्वारेव तमद्दश ततो जेतवनं गन्त्वा एतदग्रे तपेतिमं रेवतं दर्शनत्ताय यदा याति विनायको किंस भिक्खुदात्से लोकज्ञनायको लाभीनं शिवलीयज्ञो मम दिशेतु भिक्खवो सब्बलोकैतो दत्ता कीर्तये परिरासुमं किलेशाजाभिता मह्यं भवादभ्ये समूहता नागो बन्धनं छित्त्वा विहरामि अनाथवो स्वागतं वद मे आदे बुद्धदिष्टं दिशो विद्या अनुपत्ता कथं बुद्धस्य शासनं पठितं विराजतसोचरिमुखानि च अष्टमो जलविन्यासच्चिकथा कथं बुद्धस्य शासनं बुद्धपुत्रो महातेरो शिवलेजिन सावको उग्रतेजो महावीरो तेजसाजिन साधनं रक्षन्तो शीलतेजेन धनवन्तो यशस्विनो एवं तेजानुभावेन सदा रक्षतु देवलेखपट्टायिति बुद्धस्य बोधिमूले निषीदय मारसेन पमद्दन्तो सदा रक्षतु देवले दशपारमितं पद्दो पब्बजेजिन साधने गौतम साख्यपुत्रो जेतेरेण मम शिवली महासावका अशीतिंसो पुण्यतेरो यशस्विनो भवभोगकलाभिषु उत्तमो तेन शिवली एवं अचिन्त्या बुद्धा बुद्धधम्माचिन्त्या अचिन्त्येतु पदं ननं विपाकोति अचिन्त्यो तेषां गच्छेन शीलेन कान्तिमित्तफलेन च तेऽपि तं अनुरक्षन्तु विनाशनं तेषां गच्छेन शीलेन कान्तिमित्तफलेन च तेऽपि तं अनुरक्षन्तु भयविनाशनं तेषां गच्छेन शीलेन कान्तिमित्तफलेन च तेऽपि तं अनुरक्षन्तु सर्वरोगविनाशनं महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमी सर्वपत्तो बोधिमुत्तमं एतेन सत्यवाक्येन होतु ते जयमङ्गलं महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमी सर्वपत्तो बोधिमुत्तमं एतेन सत्यवाक्येन होतु ते जयमङ्गलं महाकारुणिको नाथो हिताय सर्वपाणिनं पूरयित्वा पारमी सर्वपत्तो बोधिमुत्तमं एतेन सत्यवाक्येन होतु ते जयमङ्गलं जयन्तो बोधियामूले सज्ञानं नन्दिवर्धनो एवं तुह्यं जयो होतु
जयस्सु जय मङ्गलं जयन्तो बोधिया मूले सज्ञानं नन्दिवर्धनो एवं तुह्यं जयो होतु जयस्सु जय मङ्गलं जयन्तो बोधिया मूले सज्ञानं नन्दिवर्धनो एवं तुह्यं जयो होतु जयस्सु जय मङ्गलं सत्त्वा बुद्धरत्नं औषधं उत्तमं वरं हितं देवमनुस्वारं बुद्धतेजेन सोत्तिनानस्सन्तु बद्धवा सभ्ये दुःखावोपशमिन्तु ते सत्त्वा धम्मरत्नं औषधं उत्तमं वरं परिराहोपशमनं धम्मतेजेन सोत्तिनानस्सन्तु बद्धवा सभ्ये भयावोपशमिन्तु ते सत्त्वा सङ्घरत्नं औषधं उत्तमं वरं पाहुनेयं पाहुनेयं सङ्घतेजेन सोत्तिनानस्सन्तु बद्धवा सभ्ये रोगावोपशमिन्तु ते यं किञ्चिरत्नं लोके विद्यते विविधा पुत्ररत्नं बुद्धसमं नास्ति तस्मादुत्थि भवन्तु ते यं किञ्चिरत्नं लोके विद्यते विविधा पुत्ररत्नं धम्मसमं नास्ति तस्मादुत्थि भवन्तु ते यं किञ्चिरत्नं लोके विद्यते विविधा पुत्ररत्नं सङ्घसमं नास्ति तस्मादुत्थि भवन्तु ते नास्ति मे शरणं अन्यं बुद्धो मे शरणं वरं एतेन सत्यवाक्येन होतु ते जय मङ्गलं नास्ति मे शरणं अन्यं धम्मो मे शरणं वरं एतेन सत्यवाक्येन होतु ते जय मङ्गलं नास्ति मे शरणं अन्यं सङ्घो मे शरणं वरं एतेन सत्यवाक्येन होतु ते जय मङ्गलं सब्बीतियो विवज्जन्तु सब्बरोगो विनश्यतु माते भवत्वन्तरायो सुखे दीर्घायुको भव सब्बीतियो विवज्जन्तु सब्बरोगो विनश्यतु माते भवत्वन्तरायो सुखे दीर्घायुको भव सब्बीतियो विवज्जन्तु सब्बरोगो विनश्यतु माते भवत्वन्तरायो सुखे दीर्घायुको भव भवतु सब्बमङ्गलं रक्षन्तु सब्बदेवता सब्बबुद्धानुभावेन सदा सोत्ति भवन्तु ते भवतु सब्बमङ्गलं रक्षन्तु सब्बदेवता सब्बधम्मानुभावेन सदा सोत्ति भवन्तु ते भवतु सब्बमङ्गलं रक्षन्तु सब्बदेवता सब्बगङ्गानुभावेन सदा सोत्ति भवन्तु ते अक्षतयक्षभूतानं पापज्ञानिवारणा परित्रासानुभावेन हन्तु ते समुपद्रवेण अक्षतयक्षभूतानं पापज्ञानिवारणा परित्रासानुभावेन हन्तु ते समुपद्रवेण अक्षतयक्षभूतानं पापज्ञानिवारणा परित्रासानुभावेन हन्तु ते समुपद्रवेण
अभ्येसो चक्रवालेषु यक्खा देवा च ब्रह्मणो यं अम्मेहि गतं पुण्यं सब्बसम्पत्तिसाधकं सब्बेतं अनुमोदित्वा समग्रदासने रता प्रमादरहिता हुन्तु आरक्षातु विशेषतो शासनस्य च लोकस्य बुद्धि भवतु सर्वदा शासनं च लोकं च देवा रक्षन्तु सर्वदा सुखे लभ्ये परिवारे अत्तनो अनेका सुमना हुन्तु लभ्ये ज्ञातिभिराजतो वा चोरतो वा मनुष्यतो वा अमनुष्यतो वा अज्ञितो वा उदकतो वा पिशाचतो वा कानुकतो वा कण्टकतो वा नक्षतो वा जनपदरोगतो वा असद्धामतो वा असंवृष्टितो वा असपुरिसतो वा चण्डहात्यमिक घोण कुक्कुर ऐवेच्चिक मणिलपदेवी अच्छतरक्षतो कर्मैष यक्ष रक्षसादेः नानाभयतो वा नानारोगतो वा नाना उपाद्रवतो वा रक्षं गह्णन्तु एतावता च अम्हेये सम्भृतं पुण्यसम्पदं सब्बे देवा अनुमोदन्तु सब्बसम्पत्तिसिद्धिया दानं ददन्तु श्रद्धाय शीलं रक्षन्तु सर्वदा भावनाभिगता हुन्तु गच्छन्तु देवतागता सब्बे बुद्धा बलपद्धा पच्चेकानं च यम्बलं अर्हन्तानं च तेजेन रक्षं बन्धामि सर्वतो सब्बे बुद्धा बलपद्धा पच्चेकानं च यम्बलं अर्हन्तानं च तेजेन रक्षं बन्धामि सर्वतो सब्बे बुद्धा बलपद्धा पच्चेकानं च यम्बलं अर्हन्तानं च तेजेन रक्षं बन्धामि सर्वतो आकाशट्टा च भूमट्टा देवानागामैद्धिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनं आकाशट्टा च भूमट्टा देवानागामैद्धिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनं आकाशट्टा च भूमट्टा देवानागामैद्धिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनं देवो वसतु कालेन सत्सम्पत्तिहेतु च पीतो भवतु लोको च राजा भवतु धम्मिको